धीभक्त्यादिगुणार्णवं विधीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुग्मं व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थ वेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये तृतीयः गुणोपसंहारपादः। तत्र सर्ववेदान्तप्रत्ययं चोदनाद्यविशेषाद् भेदान्नेति चेदेकस्यामपि स्वाध्यायस्य तथात्वे हि समाचारेऽधिकाराच्च सववच्च तन्नियमः दर्शयति च उपसंहारोऽर्थाभेदाद्विधिशेषवत् समाने च इति सूत्रचतुष्टयात्मकम् इदम् अधिकरणम्। तदस्मिन् अधिकरणे वैश्वानरविद्यालयः सर्ववेदान्तगता अपि न भिद्यन्ते। ब्रह्मविद्याः इति भवति, तत्र वैश्वानरविद्या उपकौशलविद्या इत्यादिरूपेण बह्व्यः विद्याः ब्रह्मविद्याः तत्र द्वात्रिंशत् ब्रह्मविद्याः वर्तन्ते। तत्र काश्चन विद्याः सर्ववेदान्तगताः अपि भवन्ति। सर्वेष्वपि वेदान्तेषु नाम उपनिषत्सु, बहुत्र उपनिषत्सु काश्चन विद्याः भवन्ति। वैश्वानरविद्यालयः तर्हि एकस्मिन् वेदान्ते विद्यमाना वैश्वानरविद्या अपरस्मिन् वेदान्ते विद्यमान वैश्वानरविद्यापेक्षया भिन्नो भवति वा इति प्रश्नः। भिद्यन्ते इति पूर्वः पक्षः, न भिद्यन्ते इति सिद्धान्तः। तदादौ अस्य अधिकरणस्य पारायणं। किं सर्वेषु वेदान्तेषु श्रूयमाणा दहरादिविद्या एका एव उत विद्यान्तरम् इति संशयः। अविशेषपुनश्रवणस्य प्रकरणान्तरस्य विद्याभेदहेतुत्वाद् विद्यान्तरमिति पूर्वः पक्षः। चोदनाफलसंयोगरूपाख्यानम् अविशेषात् प्रतिपत्तृभेदेन पुनश्रवणोपपत्तेः तत एव प्रकरणान्तरत्वाभावाच्च विद्यैक्यमिति राद्धान्तः। विद्यासु गुणसंहारादिचिन्तार्थं शाखान्तराधिकरणोक्तन्यायः तत्फलञ्च स्थिरीकृतम्। सूत्रार्थस्तु सर्ववेदान्तप्रत्ययम् एकं दहराद्युपासनं कुतः चोदनाद्यविशेषात् भेदान्नेति चेदेकस्यामपि अविशेषपुनश्रुत्या विद्याभेदावगमात् न विद्यैक्यमिति चेत् एकस्यामपि विद्यायां शाखान्तरे प्रतिपत्तृभेदात् पुनश्रवणम् अर्थवत् इति न विद्याभेदः। तेषामेव इतां ब्रह्मविद्यां वदेत शिरोव्रतं विधिवद्यैस्तु चीर्णम् इति आथर्वणिकानां शिरोव्रतस्य विद्योपदेशाङ्गत्वनियमदर्शनं विद्याभेदं द्योतयति। विद्यैक्ये हि
आधर्वणिकानामेव इति नियमो न उपपद्यते इत्याशङ्क्याः स्वाध्यायस्य तथात्वे हि समाचारेऽधिकाराच्च सववच्च तन्नियमः शिरोव्रतं न विद्याङ्गम् अपि तु स्वाध्यायस्य तथात्वे हि स्वाध्यायस्य तज्जन्यसंस्कारभाक्त्वे हि तन्नियमः नैतदचीर्णव्रतोऽधीता इत्यध्ययनसम्बन्धात् समाचाराख्ये ग्रन्थे इदमपि वेदव्रतत्वेन व्याख्यातमिति वेदव्रतत्वावगमाच्च ब्रह्मविद्यां वदेत वेदविद्यामित्यर्थः सववच्च तन्नियमः यथा हि सवहोमाः सप्तसूर्यादयः शतौदनपर्यन्ताः अथर्वणिकाग्निसम्बन्धिनः तत्रैव भवन्ति तथा इदमपि अथर्वणवेदसम्बन्धित्वेन तत्रैव भवति दर्शयति च श्रुतिः उपासनस्य सर्ववेदान्तप्रत्ययत्वं छान्दोग्ये दहरविद्यायां तस्मिन् यदन्तस्तदन्वेष्टव्यं तद्वावविजिज्ञासितव्यम् इति विहितम् अपहरपाप्मत्वादिगुणाष्टकं तैत्तिरीयके केवलं तस्मिन् यदन्तस्तदुपासितव्यम् इत्येवोक्तं तत् उभयत्वविद्यैक्यत्वे सम्भवति उपसंहारोऽर्थाभेदाद्विधिशेषवत्समाने च तदेवं सर्ववेदान्तेषु दहराद्युपासने समाने एकस्मिन् सति तत्तदुपासने वेदान्तान्तरविहितस्य गुणस्य वेदान्तान्तरे च उपसंहारः कर्तव्यः कुतः अर्थाभेदात् तद्विद्याङ्गत्वेन तदुपकाराभेदात् विधिशेषवत् यथा एकस्मिन् वेदान्ते विद्यादिविधिशेषतया विहितस्य गुणस्य तदुपकाराय उपसंहारः तथा वेदान्तान्तरेऽपि तद्विद्याङ्गत्वाविशेषात् उपसंहारो न्याय्यः अन्यथात्वाधिकरणम् इति सर्ववेदान्तप्रत्ययाधिकरणम् बहुत्र वेदान्तेषु एका एव विद्या श्रूयते वेदान्तः भिन्नः उपनिषद् भिन्ना अतः सा विद्यापि भिन्ना नाम अत्रत्यवैश्वानरविद्या तत्रत्यवैश्वानरविद्यापेक्षया भिन्ना भवति एवम् अत्रोपदिष्टदहरविद्या अन्यत्रोपदिष्टदहरविद्यापेक्षया भिन्नो भवति इति पूर्वपक्षिणाम् आशयः अतः वदन्ति किं सर्वेषु वेदान्तेषु श्रूयमाणा सर्वेषु प्रायः सर्वत्रापि दहरविद्यायाः श्रवणं भवति वैश्वानरविद्यायाः अपि श्रवणं भवति सा एका एव उत विद्यान्तरम् अविशेषपुनःश्रवणस्य यदि विद्या एका एव तर्हि एकत्रैव तस्य उपदेशः स्यात् विशिष्टरूपेण सर्वथा अभिन्नरूपेण सर्वत्रापि पुनः पुनः श्रूयते पुनः श्रवणमिति चेत् तद् भिन्नमित्येव खलु स्यात् अन्यथा पुनः श्रवणं न भवेत् पुनः श्रवणं तु अभ्यासार्थं भवति तादृशस्तु अभ्यासः तु नापेक्षितः विद्या तु एका एव स्यात् विद्यायाः उपदेश अनन्तरं तद्विद्यया एषः ध्यानोपासनादिकं करोति चेत् तदानीं तत्र अभ्यासः अपेक्षितः सा विद्या एव अन्यत्रापि बहुत्र पुनः श्राविता इति चेत् सा भिन्ना एव स्यात् एवञ्च उपपादनवेलायामपि कश्चन प्रकारः भिन्नो भवति एकत्रैव उपदेशः भवति चेत् अन्यत्र पुनः उपदेशान्तरं तत्र प्रकरणं भिन्नं स्यात् अतः प्रकरणभेदः एवञ्च प्रतिपादने केचन
प्रकाराः अपि भिन्नाः भवन्ति। अतः प्रकारभेदोऽपि स्यादेव। अतः प्रकरणान्तरस्य विद्याभेदहेतुत्वात्। अन्यत् प्रकरणं चेत् तत्र उपदिश्यमानं तु पूर्वतनप्रकरणे उपदिष्टात् भिन्नमेव भवेत्। अतः विद्याभेदस्य कृते प्रकरणान्तरं हेतुः। सा दहरविद्या पूर्वतनदहरविद्यापेक्षया भिन्ना भवति। कुतः? विद्यांतरे प्रकरणान्तरे तस्य उपदेशात् इति पूर्वपक्षिणाम् अयम् आशयः। परन्तु विधिवाक्यं प्रेरकवाक्यं चोदना इति चेत् प्रेरणा, प्रेरकवाक्यं तु उभयत्रापि समानं। तत्रापि दहरविद्यायाः विषये एव प्रेरणा दीयते, अत्रापि दहरविद्यायाः एव विषये प्रेरणा दीयते कुर्यात् इत्यादिरूपेण। अतः विधिवाक्यं तु समानमेव, तत्रापि विहितम् अत्रापि विहितम्। एवञ्च दहरविद्यायाः यत् फलं साक्षात् भगवत् साक्षात्कारः अथवा दहराकाशे अन्तः परमपुरुषस्य अनुसन्धानं तत्तु तत्रापि अस्ति अत्रापि अस्ति। एवञ्च तत्र यः दहरविद्यायाः फलसंयोगः स एव अत्रापि दहरविद्यायाः कृते फलसंयोगोऽस्ति इति तु न वक्तुं शक्यते। तत्र फलं भिन्नम् अत्र फलं भिन्नम्। अतः फलसंयोगरूप आख्यानं फलसंयोगः अपि तत्र भिन्नप्रकारेण उक्तः अत्र भिन्नप्रकारेण उक्तः भगवदनुसन्धानार्थम् इति वक्तुं न शक्यते। दहरविद्यायाः फलमिति चेत् अन्तर्यामिरूपेण विद्यमानस्य दहराकाशे विराजमानस्य तस्य परमपुरुषस्य अनुसन्धानं। तदनुसन्धानम् अन्यत्रोक्तदहरविद्यायामपि समानमेव भवति। अतः फलसंयोगः अपि अविशिष्टः अभिन्नः अविशेषात् अभिन्नात् समानत्वादित्यर्थः। प्रेरकवाक्यमपि समानं फलसम्बन्धः अपि समानः। अतः न तु श्रवणं तु भिन्नमस्ति खलु इति चेत् प्रतिपत्तारः भिन्नाः भवन्ति उपासकाः। यो उपासकः अत्र आगतः तत्कृते यथा उपपादनीयं तथैव अस्माभिः उपपादनीयं, तत् स्तरमेव अवाप्य अस्माभिः उपपादनीयं भवति। अतः प्रतिपत्तारः भिन्नाः भवन्ति, तदाधारेण तत्र श्रवणे भेदः भवति। एका एव दहरविद्या, तत्र ऋषयः आसन् ऋषिपुत्राः आसन् तेषां कृते सः उपदिशति। अत्र दहरविद्या भवति, सा राजानः भवन्ति राजऋषयः भवन्ति राजऋषिपुत्राः भवन्ति तेषां कृते उपदेशं करोति। तदानीं तदनुगुणत्वेन रूपेण अत्र उपदेशादिकं कर्तव्यं, दृष्टान्तादिकमपि भिन्नभिन्नम् उपादेयम्। अतः प्रकारः यद्यपि प्रतिपत्रभेदात् भिन्नो भवति, अतः श्रवणम् इत्याकारकं प्रतिपत्रभेदेनापि भवति। प्रतिपत्तारः तद्विद्यावेत्तारः तद्विद्यायाः उपदेशं प्राप्तुं ये परं समागताः तेषां भेदो भवति इति कृत्वा तत्र श्रवणम् इत्याकारकं तत्र यथा श्रुतं तथैव अत्र दहरविद्या श्रुता इत्येवं रूपेण न भवेत्, परन्तु प्रतिपत्रभेदेन श्रवणभेदो भवति इति कृत्वा श्रवणभेदात् अत्र विद्याभेदः इत्येवं रूपेण वक्तव्यस्य आवश्यकता नास्ति। तत एव प्रकरणान्तरत्वाभावाच्च विद्यैक्यम्। एवञ्च प्रतिपत्तारः भिन्नाः, अतः प्रकरणमपि भिन्नं भवति। प्रकरणान्तरत्वं प्रतिपत्रभेदेन भवितुमर्हति,
प्रतिपत्तारः भिन्नाः अतः श्रवणं भिन्नं भवितुम् अर्हति परन्तु प्रतिपत्तारः भिन्नः अतः श्रवणप्रकारः प्रकरणान्तरं तु भिन्नं भवत्येव अतः प्रकरणम् अपि तत् भिन्नं नास्ति प्रतिपत्तिभेदेनैव श्रवणं भिन्नं भवति प्रकरणम् इत्याकारकम् अन्यान्यप्रकरणं भवति अतः तत्र उपदेशः भिन्नरूपेण भवति परन्तु सा विद्या एका एव अतः विद्यैक्यं तथ एव यत् प्रतिपत्तिभेदेनैव प्रकरणान्तरत्व अभावाच्च प्रतिपत्तारः भिन्नः परन्तु प्रकरणं भिन्नं भिन्नं न भवितुमर्हति अतः प्रकरणभेदेन उपपादनम् इत्येवं रूपेण तत्र न वक्तव्यम् प्रकरणं भिन्नम् अतः भिन्नं भवति श्रवणप्रकारः भिन्नः अतः विद्याभेदः भवति इति उपपादनस्य आवश्यकता नास्ति अपेक्षा नास्ति यतोहि तत्र उपदेशे वेदचोदना प्रेरणा अस्ति खलु सा प्रधाना भवति एवञ्च उपदेशे फलसंयोगः प्रधानः भवति फलमपि समानं विधिवाक्यमपि समानं केवलं प्रतिपत्तारः भिन्नः इति कृत्वा भिन्नभिन्नप्रकारेण उपदेशः कृतः एकस्याः एव दहरविद्यायाः अतः विद्याभेदेन प्रकरणभेदेन विद्याभेदः भवति इत्येवं रूपेण वक्तुं न शक्यते सर्वत्रापि श्रूयमाणा धरविद्या वा भवेत् वैश्वानरविद्या वा भवेत् तत् भिन्नं न भवति एकमेव इत्यर्थः भिन्ना न भवति एका एव सा विद्या इत्यर्थः विद्यासु गुणोपसंहारादिचिन्तनार्थं शाखान्तराधिकारिणा उक्तन्यायः तत्फलञ्च स्थिरीकृतम् विद्यायां यं गुणम् उपसंहृत्य परमपुरुषस्य अनुसन्धानप्रकारः उच्यते ईश्वरस्य परमकारणस्य इति तु आलोकनीयम् गुणानाम् उपसंहारः ग्रहणं तदाधारेण परमपुरुषस्य अनुसन्धानं दहरविद्यायामेव गुणानाम् उपसंहारः यादृशः भवति इति आलोक्य तदाधारेण शाखान्तर अधिकारिणा उक्तन्यायः शाखया अन्यशाखागत अधिकारिणा उक्तः सः इति कृत्वा तत्र भिन्नरूपेण उपदेशः भवति नाम प्रतिपत्ता अधिकारी तदाधारेणैव तत्र भेदः इत्येवं रूपेण ज्ञायते परन्तु तत्र भेदो नास्ति प्रतिपत्तारः भिन्नाः इति कृत्वा एव भिन्नरूपेण सा एव विद्या अत्र उपदिष्टा भवति परन्तु विद्या तु सा एव भिन्ना न भवति अतः स्पष्टे या विद्या भवति तस्यां विद्यायां ये गुणाः उपदिश्यन्ते तेषां गुणानां सः श्रोता प्रतिपत्ता उपासकः अनुसन्धानं करोति अतः अन्यान्य विद्यासु प्रतिपत्तारः भिन्नाः अन्यान्य प्रकरणेषु स्थानेषु प्रतिपत्तारः भिन्नाः भवन्ति इति कृत्वा एव तत्र भिन्नरूपेण पुनरपि दहरविद्या अन्यत्र पुनः अपि दहरविद्या इत्येवं रूपेण उपदेशो भवति इत्यर्थः सूत्रार्थस्तु सर्ववेदान्तप्रत्ययम् एकं दहरविद्योपासनं सर्वेष्वपि वेदान्तेषु प्रतीयमानं प्रत्ययं नाम उपासनार्थं विषयो भवति खलु तत् प्रत्ययं
तत् एकमेव उपासनं ज्ञेयम् इत्यर्थः। सर्वेष्वपि वेदान्तेषु ज्ञेयं यत् दहराद्युपासनं वर्तते तत् एकमेव। कुतः? चोदनादि अविशेषात्, प्रेरणा एवञ्च फलसंयोगादिकं, विधिः एवञ्च विधिना उक्त उपासनस्य अनुसन्धानेन करणेन यत् फलं प्राप्यते तत् समानमेव। तत्र प्रोक्त उपासनस्य अनुकरणेन अनुसन्धानेन उपासकः परमपुरुषे विद्यमानानां तत्तादृशानां गुणानाम् अनुसन्धानं कर्तुं प्रभवति। तत्तु समानमेव भवति उभयत्रापि। अतः विद्यायां भेदो नास्ति, ऐक्यमेव इत्यर्थः। सत्यं, परन्तु पुनः श्रवणं तु अस्त्येव खलु तत्र। गुणानाम् उपसंहारार्थमेव भवति, प्रतिपत्तारः भिन्नाः भवन्ति, परन्तु पुनः पुनः श्रवणं तु अस्ति खलु भिन्नभिन्नस्थले। अविशेषपुनश्रुत्या विद्याभेदावगमात् पुनः पुनः अपि तस्याः एव विद्यायाः उपपादनं तत्र भवतीति कृत्वा सा विद्या भिन्ना भवेदेव। तद्वेदान्तर्गतादहरविद्या, वेदान्तान्तर्गतादहरविद्या, एवञ्च अन्य उपनिषदन्तर्गतादहरविद्या इत्येवं रूपेण तु भिन्नभिन्नरूपेण श्रवणात् तत्तादृशभेदस्तु अस्त्येव खलु। इत्येवं रूपेण पुनरपि प्राप्ते इति चेत् न एकस्यामपि विद्यायां शाखान्तरे प्रतिपत्तिभेदात् पुनश्रवणम् अर्थवत्। एकस्यामपि विद्यायां विद्या एका एव, परन्तु भिन्नशाखायामुच्यते। भिन्नशाखायामुच्यते इति चेत् तदानीं तच्छाखिनः प्रतिपत्तारः अन्ये, एतच्छाखिनः प्रतिपत्तारः अन्ये। तैत्तिरीयशाखिनः एवञ्च अन्ये कठशाखिनः, ते तु अन्ये, एते तु अन्ये। तदानीं प्रतिपत्तारः भिन्नाः भवन्ति। कठशाखिनां कृते कठशाकोक्तप्रकारेणैव गुणसंहारविधानादिकम् उपपादनीयं। तैत्तिरीयाणां कृते तदनुगुणत्वेन रूपेणैव गुणोपसंहारादिकम् उपपादनीयं। तदानीमेव तत्कृते योग्यरूपेण सा विद्या अधिगता भवति। अतः तत्रापि एकवारं दहरविद्या भवति, अत्रापि एकवारं दहरविद्या भवति। अतः स्पष्टयन्ति, यत्पूर्वमेव उक्तं समाधानं पुनः स्पष्टयति। प्रतिपत्रभेदात् पुनश्रवणं, प्रतिपत्तारः भिन्नाः भवन्ति इति कृत्वा पुनरपि सा एव विद्या यदि उपदिश्यते तर्हि सा विद्या, तद्विद्योपदेशः व्यर्थः नास्ति, प्रत्युत अर्थवत् प्रयोजनवत्। किं प्रयोजनं? एते शाखिनः प्रतिपत्तारः तदधिगच्छन्ति। यद्यपि तच्छाखिनां कृते पूर्वम् अन्यत्र उपदिष्टम्, एकस्मिन्नेव वर्गे विद्यमानानां छात्राणां कृते भिन्नभिन्नरीत्या भिन्नवर्गेषु उपदेशादिकं कुर्वन्त्यपि प्राध्यापकाः। किमर्थं? प्रतिपत्तारः भिन्नाः। किमर्थं? एकस्य कृते किञ्चित् पृथग् रूपेण, स्पेशल् रूपेण, भिन्नरूपेण उपदेशादिकं कर्तव्यम् आपतति, तदानीमेव सः अधिगच्छति।
अन्यथा तु नाधिगच्छति इत्येवं रूपेण भवत्येव। यथा लोकेपि अस्ति तथा अत्र शाखान्तरे प्रतिपत्तारः भिन्नाः भवन्ति इति कृत्वा तत्शाखानुगुणादिकम् उपादाय उपदिष्टविषयादिकम् उपादाय तत्शाखिनां कृते तस्यां विद्यायां प्रवेशः देयो भवति। अतः स्पष्टयति अत्र यत् प्रतिपत्रभेदात् पुनश्रवणं यद्वर्तते तत् अर्थवत् प्रयोजनवत्। अतः न विद्याभेदः, विद्यायां भेदो नास्ति, विद्या तु एका एव, प्रतिपत्रभेदादेव भिन्नभिन्नरूपेण उपदेशः क्रियते। परन्तु एकत्र उपदेशः सामान्यरूपेण क्रियते, अन्यत्र उपदेशः शिरोवृत्तीनां कृते क्रियते। तदानीं शिरोवृत्तीनाम् उपासनं तदुपासनम् इति उभयं तु भिन्नमेव भवति खलु। शिरोवृतम् इति चेत् शिरविषयिकव्रतं, तत्र शिखारूपं वा भवेत्, चूडारूपं वा भवेत्, अथवा ऊर्ध्वशिखारूपं वा भवेत्, किमपि तत्तादृशं शिरोव्रतं सन्धार्यैव ते तस्य उपासनं कुर्वन्ति। शिरोवृत्तीनाम् उपासनम् अशिरोवृत्तीनाम् उपासनम् इति तु भिन्नमेव खलु भवेत्। अतः विद्या तु भिन्ना एव खलु इति पुनरपि आक्षेपं कृत्वा तस्य समाधानं वदति। तेषामेवैतां ब्रह्मविद्यां वदेत शिरोव्रतं विधिवद्यैस्तु चीर्णं। यैः शिरोव्रतं श्रुत्युक्तप्रकारेण चीर्णं कृतं तेषां कृते एव एषा ब्रह्मविद्या उपदेष्टव्या इति आथर्वणिकानां मुण्डकोपनिषदि उपपादनम्। आथर्वणिकानां शिरोव्रतस्य विद्योपदेश अंगत्वोपपत्तेः। विद्यायाः उपदेशे किम् अङ्गम् इति चेत् शिरोव्रतम् अङ्गम्। यैः विधिवत् शिरोव्रतं चीर्णं तेषां कृते एव एतस्याः धरविद्यायाः उपदेशः कार्यः। ये न शिरोव्रतिनः तेषां कृते उपदेशो नास्ति। वदामः खलु वयमपि शिखायज्ञोपवीतादि सम्पन्नः एव आगच्छेत् एतादृशविद्यायाः प्राप्त्यर्थम् इत्येवं रूपेण वदामः। तदानीं यैः विधिवत् चीर्णं तैरेव तेषां कृते एव एषः उपदेशः इति ब्रह्मोपदेशे नियमः कृतः विद्योपदेश अङ्गत्वेन रूपेण नियमो दृश्यते। नियत विद्योपदेशः अनियत विद्योपदेशः इति उभयोर्मध्ये भेदो अस्त्येव। स एव भेदं द्योतयति। विद्यैक्ये हि आथर्वणिकानामेव इति नियमो न उपपद्यते। यदि विद्या एकमेव भवति, एका एव भवति, तर्हि आथर्वणिकानां कृते एव एषा विद्या, तद्भिन्नानां कृते अन्या विद्या इति भेदो न भवति। ये परम् आथर्वणिकाः शिरोव्रतादिकं सम्यक् रूपेण चीर्णं तेषां कृते एव अत्र अधिकारः इति नियमो न भवति खलु। यदि विद्या एका एव इत्येवं रूपेण उच्यते तर्हि इति चेत् पुनः भक्ति पश्यन्तु भोः, ब्रह्मविद्यायाः विषये अयं नियमः नास्ति। स्वाध्याये तत् सः नियमः स्वकीयशाखायाः अध्याये नाम अथर्वणवेदस्य शाखारूपेण विद्यमानस्य अध्ययने अयं नियमः। स्वाध्यायस्य तथात्वे समाचारे अधिकाराच्च सववच्च तन्नियमः। तथात्वे हि सा स्वाध्यायस्य तज्जन्यसंस्काराभावत्वे हि भाक्त्वे हि तन्नियमः।
तज्जन्यसंस्कारः नाम शिरोव्रतजन्यसंस्कारः। शिरोव्रतं कृत्वा ये अध्ययनं कुर्वन्ति तेषां कृते शिरोव्रतेन कश्चन संस्कारः उत्पन्नो भवति, ते एव अध्ययनं कर्तुमर्हति। अयं नियमः अध्ययनस्य कृते उपासनस्य कृते नास्ति। अतः स्पष्टयति अत्र यत् स्वाध्यायस्य तज्जन्यसंस्कारभाक्त्वे हि तन्नियमः। स्वाध्यायनियमः किमर्थं तादृशशिरोव्रतरूपसंस्कारेण शिरोव्रतरूप अनुष्ठानेन कश्चन संस्कारविशेषः जायते। तादृशसंस्कारविशेषरूपनियमः तत्र वर्तते। अतः तैः शिरोव्रतं कृत्वा एव अध्ययनं कर्तव्यम्। अतः इति अध्ययनसम्बन्धात् अध्ययनसम्बन्धे एव एतद् भवति। तत् कथं ज्ञायते? वाक्यं पश्यन्तु। नैतदचीर्णव्रतो अधीत। अचीर्णव्रतः असम्पादितव्रतः येन एतादृशं शिरोव्रतं न धारितं तेन अध्ययनं न कुर्वीत न उपासीत इति नोक्तं, न अधीयीत इत्येव उक्तम्। अतः स्वाध्याये एव सः नियमः। समाचारे अधिकाराच्च समाचारग्रन्थे इदमपि वेदव्रतत्वेन व्याख्यातमिति वेदव्रतत्व अवगमाच्च। समाचाराख्ये समाचारे चेत् तादृश श्रुत्युक्त नियमस्य आचरणं वक्तुं यः ग्रन्थः भवति, स्मृतिग्रन्थः भवति, धर्मशास्त्रग्रन्थः भवति, तत्र सर्वत्रापि एषः पूर्वाधिकारः इत्येवं रूपेण उच्यते। कः पूर्वाधिकारः? शिरोव्रतं पूर्वाधिकारः। कस्य कृते? अध्ययनस्य कृते, उपनयनस्य कृते। उपनयनं कस्मै क्रियते? कृतचौलसंस्कारस्यैव क्रियते। उपनयनेन किं क्रियते? उपनयनं नाम स्वाध्यायः। अध्ययनार्थमेव खलु उपसमीपे नयनं कुतः? स्वशाखायाः अध्ययनार्थम्। अध्ययनपूर्वभावित्वेन रूपेण किं भवेत् चेत् कश्चन संस्कारः भवेत्। कोऽयं संस्कारः चेत् शिरोवृतसंस्कारः, चौलसंस्कारः इत्येवं रूपेण वयं लोके व्यवहरामः। अतः अयम् आचारग्रन्थेपि स्पष्टरूपेण अस्मत्कृते उपलभ्यमानः वर्तते। अतः समाचारे अधिकाराच्च सः अधिकाररूपेण उपपादितः। कः? शिरोव्रतरूपः संस्कारः। कस्य कृते अधिकारः? स्वाध्यायस्य कृते अधिकारः, पूर्वाधिकारः। एतादृश अधिकारं प्राप्तः यः स एव स्वशाखायाः अध्ययनं कर्तुं योग्यो भवति। का शाखा सा? अथर्वणशाखा। अतः अन्यशाखीयः कदाचित् एतद्व्रतं न करोति चेदपि एतच्छाखीयस्तु तद्व्रतं कृत्वैव एतस्य अनुष्ठानम् अनुसन्धानम् अध्ययनं कुर्यात्। अतः स्वाध्यायस्य कृते अयं नियमः, न तु उपासनस्य कृते। इदमपि वेदव्रतत्वेन व्याख्यातमिति वेदव्रतत्व अवगमाच्च। ब्रह्मविद्यां तत्तादृशस्य कृते एव ब्रह्मविद्यां वदेत। ब्रह्मविद्यां चेत् वेदविद्यां वदेत। तत् कस्य कृते? यः शिरोव्रती तस्य कृते एव, यः संस्कृतः तत्कृते एव इति वेदविद्यां वदेत। ब्रह्मविद्याम् इत्यत्र तत्र वेदविद्या एव ग्राह्या इति वेदविद्यां वदेत इति तन्नियमः। सववच्च तन्नियमः। यथा हि सवहोमाः सप्तसूर्यादयः शतौदनपर्यन्ताः आथर्वणिकाग्निसम्बन्धिनः तत्रैव भवन्ति, तथा इदमपि
अथर्वणवेदसम्बन्धित्वेन तत्रैव भवति। यथा सवहोमः, सवहोमः इति चेत् सवः इति चेत् तत्र सूर्यः, सूर्यहोमः। कः अयम् इति चेत् सप्तसवहोमाः उच्यन्ते, सप्त सूर्यहोमाः उच्यन्ते। ते सवहोमाः सप्त शतौदनपर्यन्ताः, शतम् ओदनं, शतौदनपर्यन्ताः एते सप्तहोमाः उच्यन्ते। तेषाम् अनुसन्धानं कृत्वैव, अनुष्ठानं कृत्वैव सः आथर्वणिकः एते आथर्वणिकः अध्ययनं कर्तुं शक्नोति। तदानीं तत्र आथर्वणिकैकाग्निसम्बन्धिनः, आथर्वणिकः यो वर्तते तस्य एकस्य कृते एव प्रोक्ताः इमे नियमाः। के? सप्त सवहोमाः। कियत्पर्यन्ताः? शतौदनपर्यन्ताः इमे होमाः तत्सम्बन्धिनः एव, अतः तत्रैव भवन्ति। नाम आथर्वणिकानां विषये एव भवति, अन्येषां विषयेपि न भवति। नाम स्वाध्यायेपि स्वशाखायाः अध्ययनेपि आथर्वणिकानां कृते एव एषः नियमः, न भिन्नानां कृते। यतोहि सवहोमाः अपि तेषां कृते एव इति विहितः। अतः ते एव यथा सवहोमादिकं सप्तहोमादिकं कुर्वन्ति आथर्वणिकाः अधिकारार्थं, तद्वत् एतदपि शिरोव्रतम् इत्याकारकं तु तच्छाखिनां कृते एव पूर्वभावी संस्काररूपेण भवति इत्यर्थः। इदानीं तु सर्वेपि कुर्वन्ति, तद्विषयेपि पूर्णरूपेण धर्मशास्त्रादिग्रन्थेषु अनुमतिरस्ति, आचारग्रन्थेषु, अतः कुर्वन्ति। तत्रैव भवन्ति। तथा इदमपि अथर्वणवेदसम्बन्धित्वेन, यथा सवहोमः अथर्वणवेदसम्बन्धित्वेन भवति, तथा इदमपि अथर्वणवेदसम्बन्धित्वेनैव उपपादितं भवति इत्यर्थः। अतः दर्शयति च एतद्विषये श्रुतिरपि प्रमाणरूपेण दर्शयति, उपासनस्य सर्ववेदान्तप्रत्ययत्वं दर्शयति। कथं? छान्दोग्ये दहरविद्यायां विहितं, पुनः तस्मिन् यदन्तस्तदुपासितव्यम् इति तैत्तिरीयनारायणिके प्रोक्तम्। श्रुतिरपि एकत्रैव प्रोक्तं, पुनः अन्यत्र उपपादयति। तत्र पूर्वोक्तानामेव पुनः अनुसन्धानम्, अत्र गुणानाम् उपसंहारः अन्यत्र क्रियते। तस्मिन् यदन्तः तदुपासितव्यं, दहराकाशः तस्य अन्तः यद्वर्तते तस्य उपासनं कर्तव्यम् इत्युक्तं। तस्य अन्तः किमस्ति इति चेत् तत्र उपपादयति। तस्मिन् यदन्तः इति तत्र प्रोक्तं, तदेव अत्र तैत्तिरीयनारायणिके पुनः तस्मिन् यदन्तकः तदुपासितव्यम् इत्युक्त्वा तद्गुणादिकं किमिति चेत् अपहतपापत्वादिकम् इत्येवं रूपेण उपपादयति। नाम छान्दोग्ये गुणाः प्रोक्ताः, प्रोक्तानां गुणानामेव तैत्तिरीये तस्मिन् यदन्तः इत्यत्र तेषां गुणानां ग्रहणं भवति इत्यर्थः। अत एव वयं सर्वत्रापि वदामः गुणाष्टकः इत्येवं रूपेण। सत्यकामः सत्यसङ्कल्पः, विजरो विमृत्युर्विशोकः, विजिघत्सः, पिपासः, सत्य इत्येवं रूपेण विद्यमानाः इमे गुणाः, तेषां गुणानां च अनुसन्धानम् इति श्रुतिरेव एकत्र उक्तां दहरविद्याम् अन्यत्रापि उपपाद्य पूर्वोक्तदहरविद्यायाम् उपपादितगुणानामेव अत्र पुनः अनुसन्धानार्थं सूचयति। अतः श्रुत्या दर्शितक्रमेण वयं पश्यामः चेदपि अन्यत्र विद्यासु उपपादितदहरविद्यादिकं
एकमेव भवति भिन्नं न भवति इत्यर्थः। उपसंहारे अर्थाभेदात् विधिशेषवत् समाने च सर्ववेदान्तेषु दहराद्युपासने समाने। सर्वत्रापि उपासनेषु अन्यान्यवेदान्तेषु छान्दोग्ये एवञ्च पुनः बृहदारण्यके अथवा पुनः तैत्तिरीयनारायणे दहराद्युपासने समाने सति नाम एकस्मिन् सति तदुपासने वेदान्तान्तरविहितस्य गुणस्य तत् किमर्थम् उच्यते इति चेत् विद्या समाना भवति चेत् तदानीं किं भवति, अन्यवेदान्ते उक्तगुणाः अपि अत्र उपसंहृताः भवन्ति। यदि वेदान्तभेदेन विद्याभेदः तर्हि अन्यवेदान्ते प्रोक्तगुणानाम् एतस्मिन् वेदान्ते प्रोक्तविद्यायां पुनः उपसंहारः एव कर्तुं न शक्यते। अतः उपसंहारे अर्थ अभेदात् उपसंहारः क्रियते, अतः अयम् अर्थः भिन्नो न भवति। नाम इयं विद्या भिन्ना न भवति इत्यर्थः। तत्रोक्तः अर्थः अत्रोक्तः अर्थः उभौ अपि समानौ। कुतः? तत्र प्रोक्तानां गुणानाम् अत्र पुनः उपसंहारः क्रियते। वयमपि वदामः अत्र तु केवलम् एतदुक्तं तत्रोक्त अन्येषामपि गुणानाम् अत्र ग्रहणं कर्तव्यम्, अपकर्षादिकं कर्तव्यम् इत्यपि वदामः। अतः उपसंहारेणैव एतत् ज्ञायते एषा विद्या भिन्ना न भवति इति। कुतः? अर्थाभेदात्, अर्थस्य अभेदात् एकत्वात्, तद्विद्याङ्गत्वेन तदुपकार अभेदात्। तद्विद्याङ्गत्वेन दहरविद्यायाः अङ्गत्वेन तदुपासने तेषां गुणानाम् अत्र उपकारो भवति। नाम तादृशगुणविशिष्टत्वेन रूपेणैव तस्य अनुसन्धानं कर्तुं एषः प्रभवति। तस्मिन् यदन्तः इत्युक्तं चेत् अन्तः किमस्ति यद् अत्र नास्ति। अस्यां विद्यायां न अस्यां शाखायां न प्रोक्तं, दहरविद्यायामेव, परन्तु तत्र प्रोक्तम्। अतः ते गुणाः अत्र उपसंह्रियन्ते। तदानीम् अत्रत्यम् उपासनं योग्यरूपेण भवितुमर्हति। अतः विद्या भिन्ना न भवति, एका एव एषा। विधिशेषवत् यथा एकस्मिन् वेदान्ते वैश्वानरविद्यादिविधिशेषतया विहितस्य गुणस्य तदुपकाराय उपसंहारः तथा वेदान्तान्तरेपि इत्यर्थः। विधिशेषः नाम विधानं क्रियते, तस्य अङ्गरूपेण विद्यमानानां विषयाणाम् उपपादनम् उभयत्रापि न क्रियते, एकत्र कृतः। अतः अत्र तु तेषां अङ्गानां तु अनुसन्धानं कर्तव्यमेव। अतः स च क्रमः अत्र अनुसन्धेयो भवति। अतः स्पष्टयति विहितस्य गुणस्य तदुपकाराय तद्विद्यायाम् उपासने प्रतिपत्तुः उपकाराय। एतद्वेदान्ते अधिकारी अन्यः, प्रतिपत्ता अन्यः, तत्कृते उपपाद्यते। तदानीं तु अन्यत्र उक्तानां तु गुणानाम् उपसंहारः कार्यः। नाम यावान् विरोधो न भवति तावत्पर्यन्तम् अन्यत्र उक्तानां तु ग्रहणं कर्तुं शक्यते एव। युक्तियुक्तं ग्राह्यमेव भवति वचः योग्यरूपेण विद्यमानत्वात् अविरोधात् उपासने दृढीयत्वं तदानीमेव सम्भवति। तथा वेदान्तान्तरेपि तद्विद्याङ्गत्वाविशेषात् उपसंहारः न्याय्यः, उपसंहारः कर्तव्यः एव भवति। सः युक्तियुक्तः एव। एवम् उपसंहारादिकं क्रियते, अतः विद्या भिन्ना न भवति। अतः अन्यत्र प्रोक्तदहरविद्यादिकं तु वैश्वानरविद्यादिकं तु एकमेव, भिन्नं न भवति इत्यर्थः। सर्ववेदान्तप्रत्ययञ्चोदनाद्यविशेषात्
भेदान्नेति चेत् एकस्यामपि स्वाध्यायस्य तथा त्वे समाचारेऽधिकाराच्च सववच्च तन्नियमः दर्शयति च उपसंहारे अर्थाभेदाद्विधिशेषवत्समाने च इति सूत्रचतुष्टयपञ्चकात्मकम् इदं सर्ववेदान्तप्रत्ययाधिकरणं सम्पूर्णम्। श्रीमते रामानुजाय नमः। अथ अन्यथात्वाधिकरणम्।